सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन मन्त्री जनकमहाराजम् अपृच्छत्, महाराज, देहधारी अपि भवान् विदेही इति किमर्थं निर्दिश्यते इति। राजा जनकः क्षणकालानन्तरम् अवदत्, एतस्य उत्तरं वदिष्यामि केषाञ्चित् दिनानाम् अनन्तरम् इति। अनन्तरकाले कदाचित् प्रातः राजा कश्चित् भटम् आहूय आदिशत्, नगरे सडिण्डिमघोषं वार्तां प्रसार्यताम् यत् कस्यचित् अपराधस्य निमित्तम् अद्य सायं 4 मन्त्रिणः शूलारोपणं भविष्यति इति। ततः सः मन्त्रिणे निमन्त्रणं प्रेषितवान्, अद्य मध्याह्ने भवता भोजनाय आगन्तव्यम् इति। राज्ञः निमन्त्रणप्राप्तेः अनन्तरम् अचिरादेव भटेन क्रियमाणम् उद्घोषणं श्रुतं मन्त्रिणा। सः महत् आश्चर्यं प्राप्तवान्। राज्ञः निर्णयः प्रश्नार्हः न भवति इत्यतः सः मौनम् आश्रितवान्। राज्ञः निमन्त्रणम् उपेक्षितुं न शक्यम् इत्यतः सूचिते समये मन्त्री राजप्रासादे उपस्थितः अभवत्। तस्य मुखे उत्साहः एव न दृश्यते स्म। एतद्विषये अवधानम् अयच्छन् राजा तं भोजनशालाम् अनयत्। राज्ञः सूचनां प्राप्तवान् पाचकः तस्मिन् दिने पाके लवणस्य योजनं सर्वथा न कृतवान् आसीत्। मन्त्रिणः मनसि तु शूलारोपणविषयः एव आवर्तते स्म। अतः सः विना सम्भाषणं भोजनम् अकरोत्। भोजनस्य अनन्तरं राजा तम् अपृच्छत्, पाके लवणादियोजनं सम्यक् आसीत् ननु? भक्ष्याणि किं भवते अरोचन्त इति। तदा मन्त्री विषादेन अवदत्, महाराज, शूलारोपणवार्तायाः श्रवणस्य अनन्तरं मम मनः यथावत् स्वस्थं नास्ति। अतः भोजनावसरे मया कोऽपि स्वादः न दृष्टः, किं मधुरं किं कटु इत्यपि न ज्ञातम्। अतः लवणयुक्तत्वं लवणराहित्यं वा मया न लक्षितमेव इति। तदा राजा जनकः अवदत्, मन्त्रिवर्य, सायङ्काले शूलारोपणं भविष्यति इत्यस्य श्रवणात् भवान् भोजनावसरे देही सन्नपि विदेही जातः आसीत्। अहं तु देहस्य अस्तित्वविषये श्रद्धावान् न। अतः एव जनाः मां विदेहिनं वदन्ति। देहविषये यस्य ममकारः सर्वथा न भवेत् सः उच्यते विदेही इति। ततः सः मन्त्रिणं शूलारोपणवार्तायाः मिथ्यात्वम् उक्त्वा विदेहीपदस्य अर्थस्य ज्ञापनस्य मया एवं वार्ता प्रसारिता आसीत् इति अवदत्। गतचिन्तः मन्त्री विदेहीपदस्य अर्थम् अवगत्य राजानं प्रणम्य ततः निर्गतवान्।